श्रूयते। श्रूयते श्रूयते महोदय। अस्तु, 37 प्रसङ्गस्य सुस्वागतम्। अद्य केचन नूतनजनाः अपि आगतः, अतः स्वपरिचयं कर्तुम् उदय महोदय, भवान् शक्नोति वा अधुना एव? न श्रुतं मया वरुण महोदय, मम VPN कनेक्टेड् अस्ति, इदानीमेव डिस्कनेक्ट् कृतवान्, पुनः स्वपरिचयं दातुं शक्नोति वा भवान्? निश्चयेन निश्चयेन। अस्तु, अहमस्मि उदयः। अहं वस्तुतः हैदराबाद् नगरात् अस्मि। इदानीं मम कार्यं तु पुण्यनगरे प्रचलति। SAP इति नाम कार्यालये अहं डैरेक्टर् IT रूपेण कार्यं कुर्वन् अस्मि। श्रूयते किल? आं श्रूयते महोदय। मम संस्कृतपरिचयः तु प्रायः 5 वर्षेभ्यः पूर्वं जातमिति। आदौ अहं संस्कृतभारत्याः 10-दिनात्मक सम्भाषणशिबिरं प्रविष्टवान्। ततः आरभ्य पुनः तेषां 4 सोपानानि सन्ति किल, परीक्षाः। कोविदः न लिखितवान्, शिक्षापर्यन्तं मया परीक्षाः लिखिताः। तदनन्तरं NSKTU तः अहं डिप्लोमा इन् फङ्क्षनल् संस्कृत एकवर्षात्मक कोर्स् कृतवान्। तदनन्तरं भवन्तः जानन्ति MA प्रविष्टवान्, तत्रैव अस्माकं परिचयं सञ्जातमिति भवन्तः जानन्ति एव। एवं इदानीं तु हैदराबाद् नगरे अस्मि, पुण्यनगरं भाग्यनगरे। सम्यक् महोदय, भाग्यनगरे अस्मि इदानीं। भाग्यनगर पुण्यनगरयोः मध्ये इदानीं अस्मि। गृहात् एव कार्यं कुर्वन् अस्मि अधिकाधिकं समयं। तावदेव मम परिचयः। धन्योस्मि महोदय। उदय महोदय, महोदय, चल्लपल्ली इति चेत् कुत्र अस्ति तद् ग्रामं? चल्लापल्ली ग्रामम् इत्युक्ते आन्ध्रदेशे एव अस्ति, चल्लपल्ली ग्रामं। किन्तु मम चल्लापल्ली अस्ति दीर्घः तत्र। सः ग्रामः कुत्र अस्ति इति अहं न जाने, किन्तु वस्तुतः वयम् आन्ध्रदेशीयाः एव। किमर्थमिति चेत् ममापि चल्लपल्ली इत्येव अस्ति। ममापि अस्ति, तत्र सी न दृश्यते। सी न दृश्यते, सत्यं। मम मातुः तत् ग्रामं वर्तते। एवं वा? भवतः मातृभाषा तेलुगु एव? तेलुगु एव। एवं, आनन्दः। अस्तु, आरम्भं कुर्मः। अद्य कार्यसूच्यां किं किम् अस्ति? चित्रस्य वर्णनं कुरु, तदनन्तरम् अग्रे किं भविष्यति, अन्य सिचुवेशन् प्रस्तावना अस्ति, अहं ददामि। निशब्दोह्यम् इत्युक्ते आङ्ग्लभाषायां डम् शराड्स्, निशब्दोह्यं वयं क्रीडामः। मालती महोदय she will give the instructions. Okay, तदनन्तरं मम कथा शृणोतु। श्रीकर महोदय, कथा कस्मिन् विषये अस्ति? श्रीकर महोदय, श्रूयते वा? श्रीकर महोदय, मम ध्वनिः श्रूयते वा? श्रूयते। अस्तु, अस्तु, अग्रे गच्छामः। स्वपरिचयं तु अभवत्। श्रवणसंस्कारः श्रीमती सीमा महोदय। तदनन्तरं मधुरविजयम् उपरि किञ्चित् वयं पुनरावृत्ति कृत्वा अग्रे गच्छामः। यदि श्रीकान्त् महोदय आगतवान् चेत् न आगतवान् खलु, यदि सः आगमिष्यति चेत् प्रहीलिका अपि वयं द्रष्टुं शक्नुमः। अस्तु, आरम्भं कुर्मः। चित्रस्य वर्णनं कुरु। एकं चित्रं चिनोतु, तस्मिन् विषये 3 वाक्यानि रचयित्वा अन्यजनान् अवसरं परिणामयतु अथवा समर्पयतु। कः प्रथमं गन्तुम् इच्छति?
श्रीकर महोदय। उदय महोदय, प्रायशः किञ्चित् बैकग्राउंड नॉइज अस्ति। मत्तः वा? हा। न, बैकग्राउंड नॉइज वा? ओ अस्तु। एकनिमिषम्। महीन्दन् महोदय, भवान् आरम्भं कर्तुम् इच्छति वा? प्रयासं अस्तु। करोतु। हा। अहं द्वितीयं चित्रं शृणोमि। अस्तु। अहं नौकां पश्यामि। अत्र पञ्चजनाः षट् जनाः सन्ति। आम्। पृष्ठे सूर्यः अस्ति। अस्तु, 3 वाक्यानि अभवत्। धन्योऽस्मि। अन्य कोऽपि जनान् अवसरं समर्पयतु महोदय। भवान् एव वदतु, कः अग्रे वदति। अहं वदामि महोदय। अस्तु। द्वितीयचित्रस्य उपरि अहं वदामि। एतत् दृश्यं बेङ्गलूरुनगरे एव अस्ति। यदि वर्षाः अभवत् तर्हि अस्माकं मार्गस्य लक्षणम् एवमेव। ये जनाः सन्ति ते मान्यता टेक् पार्क् गतवन्तः। तेषां कार्यानं सर्वं जले एव मग्नः अस्ति। अतः ते एकं नौकां स्वीकृत्य कार्यालयं गन्तुं साक्षात् ते गन्तुं न इच्छति, किन्तु यः छत्रं स्वीकृत्य तिष्ठति सः मैनेजर एव। अतः सः नौकां स्वीकृत्य सर्वेषाम् आनीतवान् इति अहं मन्ये। अस्तु। प्रबन्धकः वदति अग्रे गच्छतु, अग्रे गच्छतु। प्रबन्धकः क्षम्यताम्। मार्गदर्शनं कुर्वन् अस्ति। मार्गदर्शनं करोति। मार्गदर्शनम्, आमाम्। अस्तु। पृष्ठं स्थित्वा कथं मार्गदर्शनं कर्तुं शक्यते? बैक् सीट् ड्रैविंग् इति आङ्ग्लभाषायां वदति खलु, तदेव। अद्यत्वे तु नायकाः पृष्ठः एव स्थित्वा मार्गदर्शनं कुर्वन्ति, न तु अग्रे स्थित्वा किल। अग्रे स्थित्वा करणीयं चेत् खलु। अस्तु। द्वितीयचित्र एव अस्तु। तृतीय। अस्तु। आपणम् अस्ति, आपणं नो वाट् इस् दट्, शकट न शकट मध्ये आम्रफलम् अस्ति। आम्रफलं पर्वत एव, पर्वत स्टैल्, वाट् टु से, like hill. Okay, you want to say the heaps of fruits together, huh? Yeah, bunch, no? फलराशिः वा महोदय? फलराशिः अस्ति। एका महिला आणि एक अस्ति। ते विक्रीते, नो customer, what to say, आपणं, no, विक्रेता is the seller, the buyer is ग्राहक आम्रफलम् इच्छति। स्यूतः श्वेतरङ्गस्य स्यूतः अस्ति।
Enough or more? अस्तु हा धन्योऽस्मि महोदय धन्यवादः। अन्य कः उदय महोदय महोदय हा भवान् अपि वदतु वदामि वा अहं इदानीं किं पश्यन् अस्मि तद् वदामि किं वदामः वनजा महोदयः इव अहं क्रियेटिव् नास्मि कोऽपि क्रियेटिव् एव न महोदय कोऽपि एतदेव बाधः अहं पश्यामि इदानीं यत् सञ्जातं बेङ्गलूरु मध्ये तद् विवृतं भवत्या किल अस्तु प्रथमचित्रे तु तत्र विपणिः दृश्यते तत्र आपणद्वयं वर्तेते तत्र एकस्मिन् आपणे तु प्रायः सर्वे पदार्थानि विक्रीयन्ते तत्र द्वितीय आपणे तु प्रायः वस्त्रापणमिव दृश्यते द्वितीय आपणं तु तत्र मार्गः अस्ति मार्गे द्विचक्रिकाः सन्ति अपि च कार्यानद्वयमपि दृश्यते तत्र पतिपत्नी च प्रायः क्रयणार्थं मार्गे आगतवन्तः इति विपणिं प्रति आगतवन्तः इति मन्ये तत्र बहवः जनाः अपि दृश्यन्ते क्रयणार्थं तत्र प्रायः आगतवन्तः स्युः इति पृष्ठे तु बृहत् सङ्कुलानि दृश्यन्ते अपार्ट्मेण्ट्स् इति वदामः किल आङ्ग्लभाषया प्रायः बेङ्गलूर् नगरं वा इति मम चिन्तनम् धन्योऽस्मि चित्रे पतिः स्मितं करोति पत्नीः स्मितं करोति परन्तु पतिः न शॉपिंग व्ययस्य कारणात् सर्वत्र एवमेव किल अहं वक्तुं न इच्छामि अस्तु काव्या महोदय आं महोदयः अहं प्रथमचित्रस्य उपरि वदिष्यामि अस्मिन् चित्रे विपणाः सन्ति एकं शाटिकायाः विपणमपि अस्ति बहवः जनाः सन्ति फलस्य विपणमपि अस्ति प्रायशः कारयानम् अस्ति द्विचक्रिका अपि अस्ति सम्यक् तावदेव धन्योऽस्मि राहुल महोदय अहं तृतीयचित्रम् उपरि वदिष्यामि अस्मिन् चित्रे आपणिका शाकान् फलान् च विक्रीयति ग्राहकाः तानि क्रीणातुम् आगतवन्तः क्रीणातुम् आगतवन्तः क्रेतुम् आगतवन्तः महिला फलं क्रीडति what is the last word क्रीडति no क्रीडति is play okay क्रीडति is play स्वीकरोति if you want to keep it simple आम्रफलं स्वीकरोति अस्तु धन्योऽस्मि अवश्य कोऽपि अस्ति वा अवशिष्ट श्रीकर महोदय श्रूयते वा अधुना नो चेत् वयम् अग्रे गच्छामः श्रूयते वा हा वक्तुं शक्नोति वा अवश्यम् अस्तु यत्किमपि आसीत् वक्तुं तत् सर्वे उक्तवन्तः एव अत्र द्वितीयचित्रे तु दर्शने प्रथम विचारः आगच्छति केरलायां भवन्ति खलु नौकानि तानि एव इति नौकाः वा क्षम्यताम्
तत्सर्वं दृष्ट्वा एवं केरलायाः परिसरः एव अपि च तत्र एषा स्पर्धा वर्तते इति मन्ये तदपि अस्ति सम्यक् चित्रं सम्यक् एव अस्ति एतद् दृष्ट्वा अहं वेनिस् नगरं स्मरामि तत्रापि गोण्डोला इति नाम्ना नौकाः भविष्यन्ति तत्रापि ते स्पर्धाः कुर्वन्ति यः सर्वप्रथमः भविष्यति रेस् मध्ये इत्यादि यथा वेनिस् मध्ये जलं नगरमध्ये जलं भविष्यति तथैव केरलायां बैक् वाटर्स् इति कथयन्ति खलु तथापि किञ्चित् सिमिलारिटीस् अस्ति दृष्ट्वा एवं स्मरामि समानतां पश्यामि तदर्थमेव एवं स्मरामि एवमेव मम विचारः धन्यवादः समीचीनं महोदय धन्योऽस्मि अग्रे गच्छामः अग्रे किं भविष्यति हरीशः सुरेशं प्रति वदति मम समीपे परिवर्तः इत्युक्ते चेञ्ज् नास्ति भवतः कृते 20,400 रूप्यकाणि अस्ति चेत् ददातु अहं श्वः धनं प्रतिदास्यामि परन्तु श्वः अद्य भवति अद्य ह्यः अभवत् परन्तु धनस्य विषये निःश्वासः अपि नास्ति सुरेशः चिन्तयति अधुना दूरवाणी करोमि किम् अथवा हरीशस्य गृहं गन्तव्यं वा अथवा अन्यत् किमपि करणीयं वा अग्रे किं भविष्यति सुरेशस्य पात्रं स्वीकृत्य भवान् किं वक्तुम् इच्छति अथवा कर्तुम् इच्छति इति चिन्तयित्वा वदन्तु सर्वे एकमेकं कृत्वा यदि कोऽपि हरीशस्य पात्रमपि स्वीकर्तुम् इच्छति चेत् तदपि कर्तुं शक्यते पूर्वमेव वदतु I will repeat again. I hope everyone understood the premise. आमाम् अहं हरीशस्य पात्रं स्वीकरोमि हरीशस्य पात्रं स्वीकरोतु धन्योऽस्मि सुरेशस्य पात्रं अच्छा अस्तु काव्या महोदय सुरेशः अस्तु काव्या महोदय भवती एव वदतु भवती किं कर्तुम् इच्छति प्रथमे सुरेशः दूरवाणी करोति अस्तु दूरवाणी कृत्वा हरीशस्य आम् ट्रिन् ट्रिन् ट्रिङ् ट्रिङ् हलो भोः हरीशः अहं सुरेशः नमस्ते सुरेश महोदय भवान् कथमस्ति ओ अहं तु सम्यक् अस्मि प्रथमे त्वं कुत्र अस्ति वद अहम् अत्र एव अस्मि अत्र इत्युक्ते कुत्र यत्र अहम् अस्मि तत्रैव अहम् अस्मि अस्तु तद्दिनं त्वं मम धनं स्वीकृतवान् रिटर्न् एव न दत्तवान् अहं श्वः दास्यामि तद्दिनमपि श्वः एव उक्तवान् भोः बहु दिनाः अभवत् त्वं धनमेव न दत्तवान् मम इण्ट्रेस्ट् अपि न आगतम् किं करोमि महोदय श्वः कदापि न आगच्छति यदि श्वः भवति तर्हि अद्य एव भवति खलु किन्तु भवान् मम धनं दत्तुम् आवश्यकं भोः मह्यमपि धनम् आवश्यकम् अस्ति इदानीं बहु क्रयणं मम पुत्रस्य शाला प्रारम्भं भविष्यति अहं तत्रापि फीस् दत्तुम् आवश्यकम् मम लज्जा किमपि नास्ति अहं श्वः इदानीम् अहं पात्रं त्यजामि महोदय कोऽपि अन्यः आगच्छतु प्रथमे मम धनं दत्वा अनन्तरं पात्रं त्यज
धनमपि नास्ति लज्जापि नास्ति। वंशा भगिनी मम पत्रिकायां श्वः इति लिखितवती अहं प्रतिदिनम् उत्थाय पश्यामि श्वः एव दृश्यते। आम् आम् यदि अहं चिन्तयामि श्वः दास्यामि किन्तु श्वः कदापि न आगच्छति तदेव मम समस्या। एतत् सर्वं मम समीपे न वद, मम कर्णस्य उपरि लाल् बाग् न स्थापय। हफ्ता वसूली नौ मम वेड्डिङ्ग् अपि अस्ति। मम पत्नी प्रतिदिनं डैमण्ड् नेक्लेस् दास्यतु दास्यतु इति वदति। धनम् आवश्यकं मह्यं सर्वं समीचीनं काव्या महोदय। अस्तु हलो हलो सिग्नल् एव न आगच्छति महोदय। पुनः श्वः अहं दूरवाणीं करोमि। हलो हलो एतत् सर्वं त्वं चतुरः इति अहं न जानामि, अहं जानामि, किन्तु एतत् समये मा कुरु। अहं तव गृहस्य प्रति एव आगत्य धनं स्वीकृत्य गमिष्यामि। गृहस्य बाह्ये अस्मि वा अस्ति वा? किं महोदय? सम्यक् महोदय। पुनः अन्य किमपि पुनः कर्तुम् इच्छति वा? पात्रस्य स्वीकृत्य पुनः सुरेशः, हरीशः। राहुल महोदय, सीमा महोदय। न अग्रे वा? So no one wants to try. We'll go ahead. अस्तु। निशब्दोऽयं। मालती महोदय भवती एव वदतु अग्रे किं करणीयमिति। मालती महोदय म्यूट् मध्ये अस्ति। There some proverbs I've chosen that has to be done with abhinaya. अस्तु। तर्हि वीडियो अपि ऑन करणीयं खलु? वीडियो ऑन करणीयं। Yeah, but who wants? I will send it to them. Who wants to act? अहं प्रयत्नं कर्तुं शक्नोमि। You okay? WhatsApp मध्ये प्रेषयति वा? I've sent it. दृश्यते वा? दृश्यते। यदि कोऽपि वदति चेत् एव अहं पदम् अस्ति वा? प्रथमपदं बृहत् वा? भव्य बृहत्। तृतीयपदं लघु कनिष्ठः न्यूनं चत्वारिपदं भोजनं खादति भोजनं पाकं पदार्थम् अन्नं लड्डुकं वा फलं फलं कदलीफलं फलमेव फलम् ओके चत्वार शब्दः फलं
प्रथम वा गर्वः वा अहङ्कारः Malti Mahoday, you also have to keep track of time, huh? Right. Okay. द्वितीयपदम् किम् Okay, Malti Mahoday, I give up, huh? Aham parajitah. Whom should I send it to next? It was Mahan Aramba Alpa Palam. Oh. Arambah Alpa Palam. Next I send it to Varun. You send because I don't have the numbers. Okay. Agre kaha. I will send it to you. कः अथवा का प्रयत्नं कर्तुम् इच्छति? Send it to Seema, I think, no? Seema महोदय? प्रयत्नं करोमि. वीडियो अपि वीडियो ऑन कर्तुं न शक्यते मम. तर्हि कथं? Oh, okay, let's do set who can unmute, who can turn on the video. Video कः? What is it? उदय महोदय. उदय महोदयस्य अभिनयं बहु सम्यक् एव. एवं वा? हाँ, सः अभिनेता, I think, sorry, you do skits, no? तस्य पुत्र्या सह बहु सम्यक् अभिनयं करोति. यूट्यूब् मध्ये अपि अस्ति. नाटकं, लघुनाटकं. प्रेषितवान् अहम्. चत्वारि पदानि सन्ति. द्वितीयपदं भोजनं. किमपि वदति, गायति वा? गायति, वदति. वद. ओ, न दृश्यते. न दृश्यते वा? इदानीं दृश्यते. वद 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 वा वद. उदय महोदय, भवतः हस्तः बहिः. द्वितीयहस्तं न दृश्यते. ओ, एवं वा? दृश्यते वा इदानीम्? आम् आम्. इदानीं दृश्यते. चत्वारः वा पदाः? द्वितीयपद वद. प्रथमपद राजा वदति. ओ, रामः राम वदति. राम किं वदति? प्रथम राम, द्वितीय वद. उवाच वा? चत्वार गच्छति. चलति. चलति. चलनं. शम्भुकवद. वद. गच्छ. गम. गच्छ. गम. धाव. चल. भ्रमति. हटति. Very easy.
वद वदति Should I try? वदति हाँ उदय महोदय हाँ Sorry, Mother? I think Malti Mode is trying. Huh. Is this a new one or the same one? कंठ दशकंठ रावण वदति कंठेन वदति ग्रीव नीलकंठ. Why? How do you hold the neck like this? What? Oh wait, I'll try. शिरः मोहिनी भस्मासुर. Connected with Vada, no? Vada. Correct. Something Vada. वद Some proverb with the second word Vada. Think like that. मालती महोदय सम्यक् अभिनयं कृतवती actually. Okay, I think we have to give up on this one. किमपि कार्यं वा? सत्यं वद धर्मं चर. कोऽपि सत्यं न वदति इति अर्थं. कोऽपि अत्र सत्यं न वदति. सत्यं वद धर्मं चर. धर्ममपि न चरति. किन्तु रामः किमर्थम् आगतवान्? धर्मं. ओ अस्तु. एक निमिषं मालती महोदय. अत्र शीकर महोदय अस्ति वा? सॉरी शीकर महोदय. शीकर महोदय न श्रूयते वा? अस्तु मालती महोदय प्लीज कंटिन्यू. I will do. आम् करोतु. अहम् एक्चुअली प्रष्टुम् इच्छामि कथायाः समयं. Okay, you finish that. I'll No, we don't know, so it's okay. You continue. एक निमिषं. वाक्ये कति शब्दाः? पंच शब्द. अस्तु. Third. तृतीय. मास्तु. न द्वितीय. किमपि घटमस्ति वा? घटमेव. घटति. घटम्. जलम् अस्ति वा? लिड्. पात्रमेव. पात्रविशेषः वा? हस्तः न दृश्यते भगिनी. आम् मालती महोदय. किञ्चित् श्रीकान्त् कुम्भ अस्ति वा? महोदय adjust your camera. Your hands are not visible. Then first. प्रथमं. शिरच्छेदनं. कुम्भस्य लेपनं करोति. पिधानी. लिड्. तस्य उपरि यत् पात्रं. पिधानी लिड्. उपरि आगच्छति वा? दुग्धम् उपरि आगच्छति. No proverb. I'm not cooking. Oh, Sampurnam va? What is that? No, what is that? Kumbhona. Empty pots or full pots don't mix up. Sampurna kumbha na karoti shabdam. न करोति शब्दम्. अरे वाह. श्रीकान्त् महोदय भवानेव अङ्कः प्राप्तवान्. Varun, now send the other one.
But to whom? See, there are only 3 people with video on. We are limited actually. Okay. So I'll do it. Huh? I'll do it. Or what? अहं प्रयत्नं करोमि. श्रीकान्त महोदय, भवान् वीडियो उद्घाटितुं शक्नोति वा? मम रूम् स्थितिः लज्जा भवति. तदेव प्रहेलिका. अस्तु, अहं करोमि. त्रीणि पदानि. प्रथमपदं बुद्धि. प्रथम बुद्धि एव. तृतीय धर्मः वा? बलं. धीमा. बुद्धिः बलं. बुद्धि बलं. बुद्धि something बलं. बुद्धि बलं something. बुद्धि एव बलं वा? बुद्धि उपरि बलं सम्यक्. बुद्धि नास्ति बलम् अस्ति. बुद्धि अस्ति बलं नास्ति. But I think they got it, Mahoday. I think from this, no? बुद्धि यस्य बलं तस्य. अहम् उत्तीर्णः नास्मि. ओ, बुद्धि यस्य बलं तस्य वा? बुद्धि च बलं नास्ति. It was close. बुद्धि अस्ति बलं नास्ति. चत्वारि. प्रथम. द्वितीय वा? कुम्भः. भोजनं. फलं. कदलीफलं. महोदय, पुनः हस्तः किञ्चित् बहिः गच्छति. चत्वारपदं फलं. द्वितीय पदं. किञ्चित् बहिः आगच्छति. बृहत् भवति वा? फलति वा? विकसति. इदानीं न दृश्यते. ओ, किम् अभवत्? वीडियो आफ् न दृश्यते इदानीं. I understand. No. न अवगतम्. महिला, क्षम्यताम्. पुनः हस्तः बहिः गच्छति महोदय. किञ्चित् जलम् अस्ति वा? जलं कुत्रापि पात्रे अस्ति. तस्य ट्यूब् एव अस्ति. बाटल् ट्यूब्. जलपात. Kamala. No. What is that? वृक्षमूलं. Oh, वृक्षः. वृक्ष. Now you have to get. अहं विस्मृतवान्. अन्य किम् अस्ति? वृक्षफलं.
सत्पुरुष समानम्. Second is vriksha, fourth is phalam. The next is you have to join. I don't know how to do it. Yata vriksha tata phalam. Oh. That's Samyak almost. Mohoday. Nice. Astu. I think yata tatas are very difficult to figure out. I think just like Antakshari, we should develop in Sanskritam how to come up with certain tricks for these words. Maybe you should do yata here, tata there, like that. Astu. Adhuna yadi Shrikar Mohoday asti chet katha shrotum shakyate. Shrikar Mohoday. श्रूयते वा नो चेत् अग्रे गच्छामः. काल् मध्ये अस्ति सः, परन्तु ऐ थिङ्क् सः न अस्ति. श्रूयते वा महोदय? ओ श्रूयते वा? अस्तु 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 वदतु महोदय. क्षम्यतां विलम्बं क्षम्यतां. गृहे कोलाहलम् अस्ति वा? आम् आम् तदर्थमेव किञ्चित्. मम कथा अस्ति निर्विमर्शा हि भीरवः इति नाम्ना. कथा स्वीकृता अस्ति कथासरित्सागरतः सोमदेवेन विरचितः. काव्यरूपेण अस्ति, किञ्चित् सरलभाषयामि लिखितम् अस्ति. तदन्वयं सर्वं स्वीकृत्य कथारूपेण प्रस्तुतुम् इच्छामि. अस्ति माकन्दिका नाम नगरी जाह्नवी तटे, तस्यां मौनव्रतः कश्चित् आसीत् प्रव्राजको पुरा. जाह्नवी तटे माकन्दिका नाम नगरी अस्ति इति पंक्तिः. पुरा तस्यां नगर्यां जाह्नवी तटे स्थितां नगर्यां मौनव्रतः सर्वदा मौनव्रतं पालयति इति मौनव्रतः इति अत्र नामकथा. कश्चित् प्रव्राजकः नाम भिक्षुकः, सः सन्तः इति. किञ्चित् प्रव्राजकः आसीत्. प्रविष्टो जातु भिक्षार्थम् एकस्य वणिजो गृहे, सददर्श शुभां कन्यां भिक्षमादाय निर्गताम्. भिक्षार्थम् एकस्य वणिजः, वणिक् इत्युक्ते ट्रेड्स्मैन्, बिस्नेस्मैन् इति कथितुं शक्यते. वणिक् तस्य प्रथमविभक्ति एकवचनं वणिजः, षष्ठीविभक्ति एकवचनं वणिजः. भिक्षार्थम् एकस्य वणिजः गृहे सः प्रविष्टः. सः भिक्षमादाय निर्गतां शुभां कन्यां ददर्श. नाम एका कन्या, सा वणिजः पुत्री, तां कन्यां सः पश्यति स्म. दृष्ट्वा चाद्भुतां रूपां तां स दृष्ट्वा चाद्भुतां रूपां तां स कामवशगः शटः. हा हा कष्टमिति स्मः वणिजस्तस्य शृण्वतः. अद्भुतां रूपां तां कन्यां दृष्ट्वा कामवशकः अभवत् सः. कः? प्रव्राजकः. सः शृणोति स्म. वणिजः गृहस्य पुरतः सः आगत्य हा हा कष्टमिति सः वदति स्म. सः मौनव्रतः, परन्तु मौनं भङ्गं कृत्वा हा हा कष्टमिति सः उच्चैः वदति स्म. किमद्यैवमकस्मात् त्वं मौनं त्यक्त्वोक्तवानिति तच्छ्रुत्वा वणिजं तं च परिव्राडेमवब्रवीत्. अद्य एव त्वं मौनं त्यक्तवान् किमर्थम् इति सः वणिक् पृच्छति स्म. सः मौनव्रतः हा हा कष्टम् इति यदा उक्तवान्, तद् किमर्थं मौनं भङ्गं कृत्वा एषः वदति इति सः वणिक् पृष्टवान्.
दुर्लक्षणेयं कन्या ते विवाहोऽस्या यदा भवेत् तदा ससुतदारस्य क्षयस्यात् तव निश्चितम्। सः प्रव्राजकः वदति इयं कन्या दुर्लक्षणा। सा यदा अस्याः कन्यायाः विवाहः भवति अथवा भविष्यति तदा ससुतदारस्य नाम तस्याः सुताः ये भविष्यन्ति अपि च दारः नाम तस्य पतिः इति वक्तुं शक्यते। दारस्य क्षयः निश्चितं भवति नाम एतस्याः विवाहस्य अनन्तरं क्षयः तु निश्चितमेव इति सः प्रव्राजकः वदति। तदेतां वीक्ष्य दुःखं मे जातं भक्तो हि मे भवान् तेनैव मुक्तवानस्मि त्यक्त्वा मौनं भवत्कृते। एषः वदति एतां कन्यां वीक्ष्य मयि दुःखं जातं भवान् मे भक्तः इति सः वदति। किमर्थं चेत् सः वणिक् दिननित्यं भिक्षां ददाति स्म, तदर्थमेव सः वदति भो वणिक् त्वं मम भक्तः एव, तेन भवत्कृते नाम तव शोभार्थं मौनं त्यक्त्वा एवं वदन् अस्मि इति सः वदति। तदेषा कन्यका नक्तं मञ्जूषायां निवेशिता उपरि न्यस्तदीपायां गंगायां क्षिप्यतां त्वया। एषा कन्यका एषां कन्यकां स्वीकृत्य एकं मञ्जूषायां बॉक्स कॉफिन इत्यादि मञ्जूषायां संस्थाप्य मञ्जूषायाम् उपरि दीपाम् एकं संस्थाप्य गंगायां क्षिपतु इति सः निर्दिशति। सः प्रव्राजकः एषः सन्तः सद्ब्राह्मणः इति चिन्तयित्वा सः वणिक् शृणोति। तथेति प्रतिपद्येतद् गत्वा सोऽथ वणिक् भयात् नक्तं चक्रे तथा सर्वं निर्विमर्शा हि भीरवः। अत्र कथायाः नाम आगच्छति। अथ सः वणिक् भयात् तथा प्रतिपद्य गत्वा सर्वं यथा उक्तं तथा करोति। किमर्थम् इति चेत् निर्विमर्शा हि भीरवः। यदि कश्चन कथं स्थापनीयं तत् धीरः एकः अस्ति चेत् तस्य दृढचिन्ता भविष्यति। एकः स्वामी विवेकानन्दः पुरा सः उक्तवान् स्मरामि। विवेकानन्दः उक्तवन्तः यदि अहं जानामि अहं साधुः मम विचारं साधुरस्ति इति तर्हि समग्रं विश्वम् अहं समग्रस्य विश्वस्य विचारं किमस्ति तद् डिसेण्टिङ्ग् ओपिनियन् अथवा डिसग्रीमेण्ट् किमपि अस्ति तत्सर्वम् अहं तृणम् इति चिन्तयित्वा त्यजामि। किमर्थम् इति चेत् मम मतिः दृढा अस्ति इति तेषाम् उक्तिः। तमाश्रित्य यदि मतिः दृढा अस्ति तर्हि प्रव्राजकः किमपि वदतु सः वणिक् तस्य पुत्रीं सः न मञ्जूषां न तथा करोति। मञ्जूषां स्थापयित्वा गङ्गायां क्षपति। तदर्थमेव एषा कथा आगता निर्विमर्शा हि भीरवः इति। भीरवः भययुक्ताः विमर्शां चिन्तनं न कुर्वन्ति इति अत्र कथायाः नाम। प्रव्राजकोऽपि तत्कालम् उवाच अनुचारान्
प्रव्राजकोऽपि तत्कालम् उवाचानुचारान् न जान् गङ्गां गच्छत तत्रान्तर्वहन्तीं यां च पश्यथ। सः प्रव्राजकः अपि तत्कालमेव समकालमेव अनुचारान् तस्य शिष्याः ये अनुचराः सन्ति तान् एवं वदति स्म गङ्गां गच्छत योऽयं गङ्गां गच्छत तत्र अन्तर्वहन्तीं पृष्ठस्थदीपां यां मञ्जूषां पश्यथ ताम् इह गुप्तम् आनयत। फ्लोटिंग अंतर्वहन्तीं तत्र फ्लोटिंग एका मञ्जूषा भविष्यति। कीदृशी मञ्जूषा? पृष्ठस्थदीपां मञ्जूषायाः पृष्ठभागे एकां दीपां ते एकं दीपं संस्थापितवन्तः तादृशी मञ्जूषा। तां मञ्जूषां दृष्ट्वा तां गुप्तम् आनयत। यः कोऽपि न जानातु त्वम् एतत् कार्यं कुर्वन् अस्ति इति भावनतया सः वदति। अन्तः ध्वनौ श्रुते अपि अन्तः ध्वनिः यदि शृणोति चेदपि न उद्घाटयतु इति उक्तवान्। अपि च तथेति चागता यावत् गङ्गां न प्राप्नुवन्ति ते राजपुत्रः किमप्येकस्तावत् तस्यामवातरत्। अत्र ट्विस्ट कथायां ट्विस्ट इति वक्तुं शक्नुमः। तथेति गङ्गाम् आगताः ते किमपि यावत् न प्राप्नुवन्ति इति चेत् आगतवन्तः ते अनुसारिणः तत्र स्थित्वा ते निरीक्षां कुर्वन्तः सन्ति कुत्र आगच्छति एषा मञ्जूषा इति। तत् यदा ते अपेक्षां कुर्वन्ति आगच्छति मञ्जूषा इति तत्काले एव एकः राजपुत्रः तस्या मञ्जूषायां प्रति अवातरत्। राजपुत्रः तत्र गङ्गा नद्यां तीरे सः आसीत् अन्यत्र कुत्रपि गङ्गायां। सोऽत्र वणिजा क्षिप्तां मञ्जूषां वीक्ष्य दीपतः भृत्यैरानाय्य सहसा कौतुकादुदघाटयत्। वणिजा क्षिप्तां तां मञ्जूषां दीपतः तत्र वीक्ष्य नाम तत्र दीपः अस्ति इति तं दीपं दृष्ट्वा सः गच्छति स्म। तत्र किमस्ति एतद् किमस्ति अत्र दीपः इति तद् दृष्ट्वा गच्छति स्म राजपुत्रः। भृत्यैः सहसा आनाय्य सः साहसी सहसया सः जलमध्ये क्षिप्त्वा तरणं कृत्वा स्वीकृत्य आनयति स्म। अपि च सः उद्घाटयति उदघाटयत् इति चेत् तत् भूतकाल सूचकः इति जानीमः। सः उद्घाटयति स्म। ददर्शान्तः कन्यां तां हृदयोन्मादकारिणीम् उपयेमे च गान्धर्वी विधिना तां च तत्क्षणम्। हृदयः उन्मादकारिणीं सः मोहयति हृदयं तादृशी सुन्दरी आसीत् सा इति अत्र लिखितं। तादृशी सुन्दरी तां कन्याम् अन्तः सः पश्यति स्म राजपुत्रः। तत्क्षणमेव तां सः गन्धर्वविधिना परिणयं करोति स्म। इति चेत् अधुना सा पुत्री राजपुत्रस्य पत्नी इति वयं द्रष्टुं शक्नुमः। मञ्जूषां तां च गङ्गायां
तथैव ऊर्ध्वस्थदीपिकां कृत्वा तत्याज निक्षिप्य घोरं वानरमन्तरे। सः अनन्तरं राजपुत्रः किं करोति तां स्वीकृत्य? तथैव यथा पूर्वं सा मञ्जुषा आसीत् तथा एव ऊर्ध्वस्थदीपिका आसीत्। तत्र दीपं तत्रैव संस्थाप्य दीपं प्रज्वालयति स्म। अनन्तरम् अन्तरे सा वणिजः पुत्री आसीत् खलु, तां स्वीकृत्य अन्ते घोरवानरमेकं संस्थापयति स्म। वैल्ड् मंकी इति वयं कथितुं शक्नुमः। तर्हि अथवा लङ्गूर् अपि शक्यते महोदय। घोरवानरं इत्येव लिखितं, तत् आम् लङ्गूर् इत्येव। महोदय क्षम्यतां, परन्तु अग्रे like how much more is pending because समयः अभवत्, परन्तु यदि किञ्चिदेव अस्ति महोदय, अभवत्। तथेति तस्मिन् सम्प्राप्त कन्यारत्ने नृपोत्मजे आयुस्तस्य चिन्वन्तः शिष्याः प्रव्राजकस्यते। तर्हि तस्मिन् सम्प्राप्त अत्र किं भवति? तस्मिन् मञ्जूषायां सः घोरवानरः अस्ति खलु, तां मञ्जूषां ते कः प्रव्राजकस्य शिष्याः स्वीकृतवन्तः। प्राप्ता सा मञ्जूषा तेषां प्रति ददृशुस्तां च मञ्जूषां गृहीत्वा तस्य चाण्डिकं निन्यः प्रव्राजकस्येनां सोऽथ दुष्टो जगादतन्। किं भवति? सः स्वीकृत्य यदा मञ्जूषां प्रव्राजकं प्रति ते आनयन्ति शिष्याः, तर्हि तं मञ्जूषां दृष्ट्वा सः प्रव्राजकः सन्तुष्टः। अहो एतत्तु मया उत्तमकार्यं कृतं, यत्र सा कन्या मम भविष्यति इति सः सन्तुष्टः भवति स्म। एकोऽहं साधये मन्त्रमादायैतामिहोपरि अधस्तूष्णीं च युष्माभिः शयितव्यामि मां निशाम् इति सः कथयति। किमिति चेत् अहम् एकः एताम् उपरि आदाय इमां निशामन्त्रं साधये। रात्रिसमये अहम् एतां नाम पुत्री उपरि मन्त्रं साधये। एतामहं वशीकरोमि। युष्माभिः च तूष्णीम् इह अधः शयितव्यम्। शिष्याः यूयं सर्वे गत्वा शयन्तु इत्युक्त्वा तां मञ्जूषाम् आरोप्य मठिकोपरि सपरिव्राट् विवृतवान् वणिक्कन्याभिलाषुकः। वणिक्कन्या भविष्यति इति अभिलाषः तस्य आसीत्। तत् अभिलाषेन सः मञ्जूषायाम् उपरि सः आगच्छति, आरोहयति इति सः। ततश्च तस्या निर्गत्य वानरो भीषणाकृतिः तमभ्यधावत् स्वकृतो मूर्तिमानिव दुर्नयः। यदि सः मञ्जूषाम् उद्घाटनं करोति, तत्र अन्तः अस्ति वानरः। सः वानरः तु घोरवानरः। यदि प्रव्राजकं सः वानरः पश्यति, झटिति एव तस्योपरि गत्वा तस्य अनन्तरं सतस्य दशनैर्नासां नखैः कर्णौ च तत्क्षणं चिच्छेदपापस्य कपिर्निग्रहग्न इव क्रुधा। नखैः कर्णौ च तत्क्षणं सः छेदं करोति। चिच्छेद झटिति एव कर्णं छेदयति। अक्षीमपि सः छेदं करोति। सः घोरवानरः अत्र आगच्छति। चिच्छेदपापस्य कपिः निर्ग्रहग्न इव क्रुधा।
सः पापी आसीत् खलु प्रव्राजकः भिक्षुकः साधुः तस्य पापस्य किं भवति तस्य पापस्य फलं तु यथा साक्षात् क्रोध एकः साक्षात्कारः भवति चेत् तथा गत्य सः घोरवानरः अत्र करोति इति प्रातर्बद्ध्वा च तत्सर्वं जहास सकलो जनः ननन्दस वणिक्सा च तत्सुता प्राप्तसम्पत्तिः सत्पतिः। अन्ते किं भविष्यति सः प्रव्राजकः किं भवति यदा तव पुत्र्याः परिणयः भवति तस्याः पुत्र्याः नूतनां परिवारं कुटुम्बं किं भवति तस्य कुटुम्बस्य क्षयः भविष्यति इति तत्र सः उक्तवान् खलु तत् आपोजिट् विपरीतमेव भवति यथा तस्याः पतिः तु साक्षात् राजपुत्रः एव आसीत् सः सुखी आसीत् तर्हि वणिक् अपि सः सुखी सन्तुष्टः एव आसीत् एषः पापी प्रव्राजकः तु तस्य शापम् अपि च फलम् अनुभूतवान्। अस्य कथायाः सारांशः एव साधुजनाः सद्बुद्ध्या एव किमपि कार्यं कुर्युः यदि पापं कर्तुम् अपि च किञ्चित् ममकारतः वित् ममकारः इति सेल्फिश्नेस् थ्रू सेल्फिश्नेस् किमपि स्वार्थं प्रति किमपि कर्तुम् इच्छन्ति चेत् अपि च कामरूढाः किमपि स्वार्थं कर्तुम् इच्छन्ति चेत् शापः तु एतादृशः एव भविष्यति इति किञ्चित् लघुकथा। धन्योस्मि श्रीकर महोदय। भवान् स्क्रिप्ट् अपि प्रेषयितुं शक्नोति वा कथां? अवश्यं महोदय प्रेषयामि ग्रुप् मध्ये स्थापयामि। आम् आम्। यज्ञेश महोदय भवान् अधुना वक्तुं शक्नोति किम्? आम्। अस्तु अस्तु। समय अभवत् परन्तु अहम् इच्छामि नूतनजनाः ये आगच्छन्ति एकवारं तु स्वपरिचयं दातुं शक्नोति इति। आम् अस्तु किञ्चित् मम नाम यज्ञेशः। अहं न्यू जर्सी मध्ये वसामि। अहं डिफरेंट टाइम जोन मध्ये अस्मि तत् कारणम् अहं रेग्युलर I am not able to be regular but I will be I try to be regular next time. अस्तु अग्रिमशनिवासरे पुनर्मिलामः तर्हि। आम् आम् अवश्यम्। अस्तु अहं चिन्तयामि सीमा महोदय अधुना नास्ति अतः अग्रे गच्छामः। इन्फैक्ट् वीरकम्पराय चरितं गङ्गादेव्याः विरचित। अहं चिन्तितवान् अद्य 7 to 12 पुनरावृत्तिं कृत्वा किञ्चित् चर्चा कुर्मः इति, परन्तु समयः नास्ति अतः एतत् सर्वम् अग्रिमशनिवासरे वयं स्वीकुर्मः। अस्तु अत्र एव स्थापयामः। अग्रिमवासरे एकनिमिषं क्षम्यतां प्रहीलिका अपि अस्ति तदनन्तरं वयं I think we can quickly share your screen. How's the share screen? I forgot how to share the screen. Okay. I thought present now meant like an attendance. Why am I saying attendance? I got confused. Anyway. दृश्यते वा? न दृश्यते? दृश्यते। This was all last week's. वृद्धः पशुः टपनृत्यः करोति अपि च रुदिनेषु अनुप्रासः अनुप्रासं करोति. It rhymes with cries. किम् एतत् पशुः?
कोऽपि गेसस् अस्ति वा? पशुः मम धुनेषु वा? Sorry, what is धुनेषु? Dhaneshu is tunes, I think, no? Tune. I thought it was tune. That's in Hindi. Is it the same in Sanskrit? I just thinking. Oh, Dhuna. Uday Mahoday, I thought... think I trust your... भवता लिखिता प्रहेलिका वा एषा अथवा I create the sentence structure, grammar. I am still struggling, but etat grammar dictionary or translate na use kritavan. So I don't know if rudineshu is also the right word for crying. So मयि रुदितेषु प्रायः सतिसप्तमी स्यात् तत्र मयि रुदिते सति अनुप्रासः च करोति एवमपि वक्तुं शक्यते. Okay. But English is the what I wanted to convey is English. Old animal tap dances in tunes. Times of silly cries. उद्धः पशुः वा? न ज्ञायते महोदय. Okay. Astu. What is the answer, Mahoday? My answer was the grandfather's walking stick. It's old, and to the child, the child will take it and do whatever it wants. So that the tapping of the stick, it rhymes with the baby's cries, and it sounds like tap dancing when you tap the walking stick. So wait, the animal is the stick. It's old animal. Because as a child you can use it as you get the same sound of a horse from maybe Mahoday, instead of pashu you can use the jiva, because I think you are personifying a stick, right? But it's not an animal. So maybe this jiva or something like that. Possible. Astu. Do you want to present the next one over the group itself? Sure. If it is still too late. I think today we got delayed a bit, but thank you no all. worries. Yeah, I hope you enjoyed it. Agrima Shanivasare Punarmilamah. Shubhratri. Ram Ram. बहुत सम्यक् अस्ति. शुभरात्रिः. पुनर्मिलामः.